अमोघशिवकवच स्तोत्रम् अथ ध्यानं वज्रदष्टं त्रिनयनं कालकण्ठमरिन्दमं सहस्रकरमप्युग्रं वन्दे शम्भुमुमापतिं रुद्राक्षकङ्कडलसत्करदण्डयुग्मः पालान्तरालसिद्धस्मधृतत्रिपुण्ड्रः पञ्चाक्षरं परिपठन् ध्यायन् सदा पशुपतिं शरणं व्रजेथा अतः परं सर्वपुराणगुह्यं निहसे सपापौघहरं पवित्रं जयप्रदं सर्वविपत्रमोचनं वक्ष्यामि शैवं कवचं हितायते रिषभौ उवाच नमस्कृत्य महादेवं विश्वव्यापिनमीश्वरम् वक्ष्ये शिवमयं वर्म सर्वरक्षाकरं नृणां शुचौ देशे समासीनो यथावत्कल्पितासनः जितेन्द्रियोजितप्राणश्चिन्तयेच्छिवमव्ययम् हृत्पुण्डरीकान्तरसन्निविष्टं स्वतेजसा व्याप्तनभोऽवकाशम् अतीन्द्रियं सूक्ष्ममनन्तमाद्यं ध्यायेत्परानन्दमयं महेशम् चिरं चिदानन्दनिमग्नचेताः षडक्षरन्याससमाहितात्मा शैवेन कुर्यात्कवचेन रक्षां मां पातु देवोऽखिलदेवतात्मा संसारकूपे पतितं गभीरे तन्नामदिव्यं वरमन्त्रमूलं धुनोतु मे सर्वमघं हृदिस्थं सर्वत्र मां रक्षतु विश्वमूर्तिर् ज्योतिर्मयानंदघनशिदत्मा अणो रहीीयानुसक्तिरेक स ईश्वर पा भयादेषा यो भूस्वेण बिहर्ति विश्व पायात भूमिर्गिरीशोष्टमूर्ति योपा स्वूपे नीण कौती सजीवन शोवत मंजेभ्य कसा ने भुवना दग्ध्वा सर्वाणि यो नृत्यति भूरिलीलः सकालरुद्रोऽवतु मां दवाग्नेर्वात्यादिभीतेरखिलाच्चतापात् प्रदीप्तविद्युत्कनकावभासो विद्यावराभीतिकुठारपाणिः चतुर्मुखस्तत्पुरुषस्त्रिनेत्रः प्राच्यां स्थितं रक्षतु मामजस्रं कुठारवेदाङ्कुशपाशशूल दधानः चतुर्मुखो नीलरुचिस्त्रिनेत्रः पायादघोरो दिशि दक्षिणस्यां कुन्देन्दुशङ्खस्फटिकावभासो वेदाक्षमालावरदाभयाङ्कः त्र्यक्षश्चतुर्वक्त्र उरुप्रभावः सद्योऽधिजातो वतु मां प्रतीक्ष्यां वराक्ष सरोजकिञ्जल्कसमानवर्णः त्रिलोचनश्चारु चतुर्मुखो मां पायादुदिच्यां दिशि वामदेवः वेदाभयेष्ठाङ्कुशपाशटङ्कपालढक्काक्षकशूलपाणिः शितद्युतिः पञ्चमुखोऽवता न मामी सान ऊर्ध्वं परमप्रकाशः मूर्धा नमव्यान्मम चन्द्रमौलिर् भालं ममाव्यादघभालनेत्रः नेत्रे ममाव्याद्भगनेत्रहारी नासां सदा रक्षतु विश्वनाथः पायाच्छ्रुतौ मे श्रुतिगीतकीर्तिः कपोलमव्यात्सतम् कपाली वक्त्रं सदा रक्षतु पञ्चवक्त्रो जिह्वां सदा रक्षतु वेदजिह्वः कण्ठं गिरीशोवतु नीलकण्ठः पाणिद्वयं पातु पिनाकपाणिः दोर्मूलमव्यान् मम धर्मबाहुर्वक्षस्थिलं दक्षमखान्तको व्यात् ममो पातु गिरीन्द्रधन्वा मध्यं ममाव्यान्मदनान्तकारी हेरम्बतातो मम पातु नाभिं पायात्कटीन्धुर्जटिरीश्वरो मे ऊरुद्वयं पातु कुबेरमित्रो जानुद्वयं मे जगदीश्वरो व्यात् पुङ्गवकेतुरव्यात् पादौ ममा व्यात् सुरवन्द्यपादः महेश्वरः पातु दिना दीया मां वामदेवः त्रिलोचनः पातु तृतीययामि वृषध्वजः पातु दिनान्त्ययामि पायान्निषादौ शशिशेखरो गङ्गाधरो रक्षतु मां निशीथे गौरीपतिः पातु निशावसाने मृत्युञ्जयो रक्षतु सर्वकालम् अन्तः स्थितं रक्षतु शङ्करो मां स्थाणुः सदा पातु बहिः स्थितं मां तदन्तरे पातु पतिः पशूनां सदा शिवो रक्षतु मां समन्तात् तिष्ठन्तमव्याद्भुवनैकनाथः पायाद्व्रजन्तं प्रमथाधिनाथः वेदान्तवेद्योऽवतु मां निषण्डं मामव्ययः पातु शिवः शयानं मार्गेषु मां रक्षतु नीलकण्ठः शैलादिदुर्गेषु पुरत्रयारिः अरण्यवासादिमहाप्रवासे पायान्मृगव्याध उदारशक्तिः कल्पान्तकाटोपपटुप्रकोप स्फुटाट्टहासोच्चलिताण्डकोशः घोरारिसेनार्नवदुर्निवार महाभयाद्रक्षतु वीरभद्रः पत्यस्वमातङ्गरथावरूढ सहस्रलक्षायुतकोटिभीषणम् अक्षौहिणीनां शतमाततायिनां छिन्द्यान्मृडो घोरकुठार धारय निहन्तु दस्यून्प्रलया नलार्चिल्ज्वलत्रिशूलं त्रिपुरान्तकस्य सादूल सिंहर्चबृकारि हिंस्रान्स धनु पिनाक दुर्गति दुर्गतिदौर्मन से दुर्भिक्ष दुर्व्यसन दुह्सह दुशांसी उत्पातपिशीतिमसग्रहाधी शनाशयत मे जगता ॐ नमो भगवते सदाशिवाय सकलतत्त्वात्मकाय सर्वमन्त्रस्वरूपाय सर्वयन्त्राधिष्ठिताय सर्वतन्त्रस्वरूपाय सर्वतत्त्वविदूराय ब्रह्मरुद्रावतारिणे नीलकण्ठाय पार्वतीमनोहरप्रियाय सोमसूर्याग्निलोचनाय भस्मोद्धोलितविग्रहाय महामणिमुकुटधारणाय मणिक्यभूषणाय सृष्टिस्थि प्रलय काल रौद्रवता दक्षाधरध्वंसकाय महाकाल भेदनाय मूलाधारैकनल तत्वाताय गंगाधराय त्रिवर्गसाधनाया षाश्रियायेदा त्रिवर्ग साधनायानंदकोटिब्रह्मयकायानंदवासुक तक्षक करकोटक शंकुलिक पद्म महापद नेत्यष्ट महानाग कुलभूषणाय प्रणवस्वरूपाय चिदाकाशाय आकाशदिकस्वरूपाय ग्रहनक्षत्रमालिनी सकलाय कलंक सकल लोकैक कर्त्रे सकल लोकैक भर्त्रे सकल लोकैक संघरते सकल लोकैक गुरुवे सकल लोकैक साक्षीने सकलनिगमगुह्याय शकलवेदान्तपारगाय शकल शकल शशांक सकलोकैकशङ्कराय शशाङ्कशेखराय शाश्वतनिजावासाय निराभासाय निरामयाय निर्मलाय निर्लोभाय निर्मदाय निश्चिन्ताय निरहङ्काराय निरङ्कुशाय निष्कामाय निरुपद्रवाय निरवध्याय निरन्तराय निष्कारणाय निरन्तकाय निष्प्रपञ्चाय निःसङ्गाय निर्द्वन्द्वाय निराधाराय निरागाय निष्क्रोधाय निर्मलाय निष्पापाय निर्भयाय निर्विकल्पाय निर्भेदाय निष्क्रियाय निस्तुल्याय निःसंशयाय निरंजनाय नित्य शुद्ध बुद्ध पिपूर्ण सच्चिदानन परम शांत तेजो तेजोपाय तेजोमयाय जय जय रुद्र महारौद्र भद्रवता महाभैरव कालभैरव चर्म पाशांकुश शूल चाप बाण गदा भिंदी पाल तोमर मुसल मुसलमुद्गर पास परिघ भुसुण्डीशतघ्निचक्राद्यायुध भीषणकर सहस्रमुखदष्ट्राकराल वदन विकटाट्टहास विस्फारित नागेंद्र, नागेंद्र, हार नागेंद्र बलय नागेंद्र चर्मधर मृत्युञ्जय त्र्यम्बक त्रिपुरान्तक विश्वरूप विरूपाक्ष विश्वेश्वर वृषभवाहन विषविभूषण विश्वतोमुख सर्वतो रक्ष रक्ष मां ज्वल ज्वल महामृत्युमपमृत्युभय नाशय नाशय चोरभयमुत्सादयोत्सादय विषसर्पभयं शमय शमय चोरान् मारय मारय मम शत्रूनोच्चाटयोच्चाटय त्रिशूलेन विदारय विदारय कुठारेण भिन्दि भिन्दि खड्गेन छिन्धि छिन्धि कट्वाङ्गेन विपोथय विपोथय मुसलेन निष्पेषय निष्पेषय बाणैः सन्ताडय सन्ताडय रक्षाशी भीषय सय भीषया शेषूतानी विद्रावय विद्रय कूष्माडवेताल मरीच ब्रह्मसणा संसय माभ कुरु कुर नरक महाभयान माधरोधर संजीवय संजीवय क्षुत्रिभ्याय याप्याय दुखा मामानन्दयानन्दय शिवकवचेन मामाक्षादयाच्छादय मृत्युञ्जय त्र्यम्बक सदाशिव नमस्ते नमस्ते रिषभौवाच इत्येतत्कवचं शैवं वरदं व्याहृतं मया सर्वबाधाप्रशमनं रहस्यं सर्वदेहिनां यः सदा सदाधारयेन्मर्त्यः शैवं कवचमुत्तमं न तस्य जायते क्वापि भयं शम्भोरनुग्रहात् क्षीणाु प्राप्त मृत्युर्वा महारोग तो सुखम्वानोंती दीर्घमाुष्य विंदतीदारिद्र्यशन सौमंगल्यवर्धन योधत्ते कवच शैर पूज्य से महापातक संघातर्मुच्य चोप पतकन्ते मुक्तिमानोंती शिव वर्मा त्वमपि श्रद्धया वत्सैवं कवचमुत्तमं धारयस्व मया दत्त्वं सद्यः श्रेयो ह्यवाप्स्यसि सूतौ उवाच इत्युक्त्वा ऋषभो योगी तस्मै पार्थिवसू नवे ददौ शङ्खं महारावं खड्गं चारिणिसूदनं पुनश्च भस्मसंमन्त्र्या तदङ्गं परितोस्पृशत् गजानां षट्सहस्रस्य त्रिगुणस्य बलं ददौ भस्म बलैश्वर्य धृति स्मृति सराजपुत्र सुसुभे सरदर्क इव श्रििया तमा खड्गो नृपनंदनमेषो दत्तस्तपनो मंत्रुभा शितम खडम यस्म दर्शयसे स्फुटम स सद म्रियते शत्रु साक्षा मृत्युरपीय अस शंख से निर्माद ये शृण्वती तबाही ते मूर्छिता पतिष्य न्यस्तशाखा विचेतना खड्गशंखा विमौदिव्यौ परसैन्य विनाशनौ आत्मसैन्य पक्षाण सौर्यतेजो विवर्धनौ एतयोश्च प्रभावेण शैवेन कवचेन च त्रिसठ सहस्र नागानां बलेन महतापि च भस्मधारण सामर्थ्यं शत्रु सैन्यं विजेष्यसि प्राप्य सिंहासनं पित्यं गोप्तासि पृथ्वीमिमास् समात्रिकम् भद्राययुम सम्यगनुशास सोथ योगी स्वैरतिगतियऊ श्रीस्कंदपुराणे ब्रह्मोत्तरखंडे समाप्तम प्रिय प्रियदर्शको यह स्तोत्र बहुत ही प्रभावशाली है इस स्तोत्र का पाठ करने से किसी भी प्रकार का भय नहीं रहता आप इसका नित्य पाठ करें और हमारे चैनल को भी सब्सक्राइब कर लें वीडियो को शेयर करें लाइक करें।